अथ सप्तदशोऽध्यायः श्रीशुक उवाच यतश्चान्तर्हितोऽनन्तस्तस्यै कृत्वाधिशे नमः विद्याधरश्चित्रकेतुश्च चारगगनेचरः सलक्षं वर्षलक्षाणाम् अव्याहतबलेन्द्रियः स्तूयमानो महायोगी मुनिभिः सिद्धचारणैः कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरस्त्रिभिर्गापयन् हरिभीश्वरम् रेमे विद्याधरस्त्रिभिर्गापयन् हरिमीश्वरम् एकदा स विमानेन विष्णुदत्तेन भास्वता गिरीशं ददृशे गच्छन् परीतं सिद्धचारणैः आलिङ्ग्याङ्गीकृतां देवीं बाहुना मुनिसंसदि उवाच देव्या शृण्वत्या जहासोच्चैस्तदन्तिके चित्रकेतुरुवाच एष लोकगुरुः साक्षाद्धर्मं वक्ता शरीरिणाम् आस्ते मुख्यः सभायां वै मिथुनी भूय भार्यया जटाधरस्तीव्रतपा ब्रह्मवादिः सभापतिः अङ्गीकृत्य स्त्रियं चास्ते गतह्री प्रकृतो यथा प्रायश प्राकृताश्चापि स्त्रियं रहसि बिभ्रति अयं महाव्रतधरो बिभर्ति सदसि स्त्रियं श्रीशुक उवाच भगवानपि तच्छ्रुत्वा गृहस्त्यागाधीनृप तूष्णीं बभूव सदसि सभ्याश्च तदनुव्रताः इत्यदद्वीर्यविदुषी ब्रुवाणि बह्वशोभनं रुषाः देवी दृष्टाय निर्जितात्माभिमानिने पार्वत्युवाच अयं किमधुना लोके शास्तादण्डधरप्रभुः अस्मद्विधानां दुष्टानां निर्लज्जानां च विप्रकृत् न वेदधर्मं किल पद्मयोनिर् न ब्रह्मपुत्रा भृगुनारदाद्याः न वै कुमारकपिलो मनुश्च येनो विषेधन्त्यतिवर्तिनं हरम् एषामनुद्येयपदाब्जयुग्मं जगद्गुरुं मङ्गलमङ्गलं स्वयं यक्षत्रबन्धो परिभूय सूरीन् प्रशास्ति दृष्टस्तदयं हि दण्ड्यः नायमर्हति वैकुण्ठपादमूलोपसर्पणं सम्भावितमर्तिस्तब्धः साधुभिपर्युपासितम् अत पापीयसीं योनिम् आसुरीं याहि दुर्मते यतेह भूयो महतां न कर्ता पुत्रकिल्बिषम् श्रीशुक उवाच एवं शप्तश्चित्रकेतुर्विमानादवरुह्यसः प्रसादयामास सतीं मूर्ध्नानम्रेण भारत चित्रकेतुर्वाच प्रतिगृह्णामि ते शापम् आत्मनोऽञ्जलिनाम्बिके देवैर्मर्त्याय यत्प्रोक्तं
पूर्वदिष्टं हि तस्य तत् संसारचक्र एतस्मिन् जन्तुरज्ञानमोहितः भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा नैवात्मानः परश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारं मन्यते प्राज्ञ आत्मानं परमेव च गुणप्रवाह एतस्मिन् कश्चापकोन्भनुग्रहः गुणप्रवाह एतस्मिन् कश्चापकोन्भनुग्रहः कस्वगो नरकको वा किं सुखं दुःखमेव वा एकसृजति भूतानि भगवानात्ममायया येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कलः न तस्य कश्चेदयितप्रतीपो न ज्ञातिबन्धुर्न परो न च स्वः रमस्य सर्वत्र निरञ्जनस्य सुखेन राघ कुत एव रोषः तथापि तच्छक्ति विसर्ग येषां सुखाय दुःखाय हिताहिताय बन्धाय मोक्षाय च मृत्युजन्मनोः शरीरिणां संसृत एव कल्पते अथ प्रसादयेन त्वां शापमोक्षाय भामिनी यन्मन्यसे असाधूक्तं मम तक्षं यतां सति श्रीशुख उवाच इति प्रसाद्य गिरिशौ चित्रकेतुररिन्दम जगाम स्वविमानेन पश्यतोस्मयतोस्तयोः ततस्तु भगवान् रुद्रो रुद्राणीमिदमब्रवीत् ते वर्षे दैत्यसिद्धानां पार्षदानां च शृण्वतां श्रीरुद्र उवाच दृष्ट्वा यसे सुश्रोणे हरेरद्भुतकर्मणः माहात्म्यं भृत्यभृत्यानां निःस्पृहाणाम् आत्मनां नारायण परा सर्वे न कुतश्चन बिभ्यते स्वर्गापवर्गनरकेष्वपि तुल्यार्थदर्शिनः स्वर्गापवर्गनरकेष्वपि तुल्यार्थदर्शिनः देहिनां देहसंयोगाद्वन्द्वानीश्वरलीलया सुखं दुःखं मृतिर्जन्म शापोऽनुग्रह एव च अविवेककृतपुंसो ह्यर्थभेद इवात्मनि गुणदोषविकल्पश्च विधेव स्रजेवत्कृतः वासुदेवे भगवते भक्तिमुद्वहतां नृणां ज्ञानवैराग्यवीर्याणां नेह कश्चिद्व्यपाश्रयः नाहं विरिञ्चो न कुमारनारदो न ब्रह्मपुत्रा मुनयः सुरेशाः विदामयस्येहि तमंशकांशका न तत्स्वरूपं पृथगेशमानिनः न ह्यस्यास्ति प्रियः कश्चिन्न प्रियस्वपरोऽपि वा आत्मत्वात् सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चायं महाभागश्चित्रकेतुप्रियोऽनुगः सर्वत्र समदृक्षान्तो ह्यहं चैवाच्युतः
प्रियः तस्मान्न विस्मयकार्यः पुरुषेषु महात्मसु महापुरुषभक्तेषु शान्तेषु समदर्शिषु श्रीशुक उवाच इति श्रुत्वा भगवतः शिवस्योमाभिभाषितं बभूव शान्तधीराजन् देवी विगतविस्मया इति भागवतो देव्याः प्रतिशब्दोमलन्तमः मूर्ध्ना सञ्जगृहे शापम् एतावत्साधुलक्षणम् जज्ञे त्वष्टुर्दक्षिणाग्नौ दानवीं योनिमाश्रितः वृत्रयित्यभिविख्यातो ज्ञानविज्ञानसंयुतः एतत्ते सर्वमख्यातं यन्मां त्वं परिपृच्छसि वृत्रस्यासुरजातेश्च कारणं भगवन्मतेः इतिहासमिमं पुण्यं चित्रकेतोर्महात्मनः माहात्म्यं विष्णुभक्तानां श्रुत्वा बन्धात् विमुच्यते य एतत् प्रातरुत्थाय श्रद्धया वाग्यतः पठेत् इतिहासं हरिं स्मृत्वा स याति परमां गतिम् इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुशापो नाम सप्तदशोऽध्यायः